तत्र वायु प्रकरणं जातम्। मया पूर्वं पूर्वस्मिन् सत्रे एतत् सूत्रद्वयं विशिष्य अन्यथा व्याख्यातम्। तस्मादागमिकमित्यनन्तरं कर्म संज्ञाकर्म तु अस्मद्विशिष्टानां लिङ्गम् इत्यस्य पुनः एवं प्रत्यक्षप्रवृत्तत्वात् संज्ञाकर्मणः इति सूत्रद्वयस्य अन्यभाष्यानुसारेण व्याख्यानं मया कृतं। तेन एतत् सूत्रद्वयम् अस्मिन् प्रकरणे सम्यक् सङ्गच्छति। अन्यथा वायुप्रकरणे ईश्वरस्य कः प्रसङ्गः इत्यस्य उत्तरं न भवति। अतः उपस्कारभाष्यापेक्षया विवृत्त्यनुसारं व्याख्यानं समुचितमिति मे भाति इति व्याख्यानं कृतं। तत् संज्ञाकर्म तु अस्मद्विशिष्टानां लिङ्गम्। इदानीं प्रत्यक्षप्रवृत्तत्वात् संज्ञाकर्मणः, संज्ञाकर्म इति एकं पदं स्वीकृत्य संज्ञाकर्मणः प्रत्यक्षप्रवृत्तत्वात् तद् अस्मद्विशिष्टानाम् अस्मद्विलक्षणानां लिङ्गं, संज्ञाकर्म तु अस्मद्विलक्षणानां लिङ्गम्। अर्थात् एतेन अस्मिन् वायुप्रकरणे ईश्वरप्रकरणं नायातम्, अपि तु वायुप्रकरणसङ्गतमेव सङ्गतस्यैव प्रश्नस्य समाधानं प्रदत्तमिति सर्वं सुसम्पन्नं जातम्। तदनन्तरं च आकाशविषये विचारः कृतः। आकाशविषयेपि अवकाशप्रदत्वात् आकाशम् आकाशम् इति आकाशस्य भूतेषु अन्यतमत्वेन अङ्गीकृतस्य द्रव्यमिति नोच्यते। सांख्येषु द्रव्यमिति नोच्यते। पंचभूतेषु अन्यतमं भवति आकाशम्। नैयायिकेषु वैशेषिकेषु आकाशं तावत् द्रव्यं न तु सांख्येषु। सांख्यानां मते आकाशं तावत् तत्त्वं, भूततत्त्वं। तत् भूतेषु पञ्चसु भूतेषु आकाशमपि एकं भूतं। तत्र अवकाशप्रदत्वात् अन्यानि भूतानि अवकाशप्रतिबन्धकरूपाणि भवन्ति। अन्यस्य द्रव्यान्तत्वान्तरस्य प्रवेशः तत्र न सम्भवति। एवं तानि तत्त्वानि प्रतिबद्धन्ति। यथा पृथिवी, वायुः, पृथिवी अपि तेजस्सु, एतेषु द्रव्येषु पदार्थेषु कदाचित् अन्यस्य तत्त्वस्य भूतस्य प्रवेशः प्रतिबद्धो भवति। तत्त्वान्तरप्रतिबन्धः तत्र अस्ति। आकाशे तावत् तत्त्वान्तरप्रतिबन्धो नास्ति इति तेषां मतं पुरस्कृत्य निष्क्रमणं प्रवेशनम् इत्याकाशस्य लिङ्गम् इत्युक्त्वा तदलिङ्गम् इति तस्य खण्डनं कृत्वा तैः आकाशस्य साधनाय शब्दः लिङ्गत्वेन प्रयुक्तः। अत्र लिङ्गत्वेन प्रयुक्तः इति वायौ अपि स्पर्शः लिङ्गमित्युक्तम्, आकाशे शब्दो लिङ्गमित्युक्तं। तस्य अर्थः कः इति चेत् हेतु लिङ्गम् इत्यस्य अनुमानस्य साधकम् इत्येव अर्थः, न तु साक्षात् अनुमाने हेतुभूतं लिङ्गम् अत्र उच्यते इति नार्थः। यतः यदि भवन्तः अनुमानं पश्यन्ति, शब्दः इति शब्दं पक्षीकृत्य अनुमानं क्रियते। तत् लिङ्गमिति कथं पक्षो जातः इति भवन्तः न पृच्छन्तु। समग्रस्य अनुमानस्य प्रधानतमम् अंशं
निरूपयति सूत्रकारः। एवञ्च शब्दः इति शब्दं पक्षीकृत्य क्वचिदाश्रितः इति साध्यते। तेन क्वचिदाश्रितः इति साधनकाले सिद्ध्यमानं द्रव्यम् आकाशं सिद्ध्यति। शब्दत्वात् गुणत्वात् वा, एवञ्च गुणत्वं वा शब्दत्वं वा तत्र लिङ्गं हेतुः तस्य गमकं भवति शब्दः इति। एवञ्च तावदेव तत्र उक्तं सूत्रे कार्यगुण कारणगुणपूर्वकः कारणगुणनिष्ठः। एवञ्च शब्दः स्पर्शवताम् अगुणः कार्यान्तर अप्रादुर्भावाच्च शब्दः स्पर्शवताम्। शब्द एव तत्र लिङ्गं, तत्र इतरत्र शब्दो नास्ति इति दर्शयित्वा कारणगुणपूर्वकः कार्यगुणो दृष्टः इति नियमेन पृथिव्यादिषु शब्दः न सम्भवति। यतः पृथिव्यादिषु शब्दस्तावत् पृथिव्यादिषु ये गुणाः सन्ति ते गुणाः कारणगुणपूर्वकाः दृष्टाः। नीलरूपम् उत्पन्नं तर्हि अवयवे नीलरूपम् अपेक्षितम्। यदि पृथिव्यां गन्धो वर्तते, अवयवे यः गन्धः तेन गन्धेन अवयवेनि गन्धः उत्पद्यते। रूपं, रसः, गन्धः, स्पर्शः सर्वे गुणाः विशेषगुणाः सर्वे पृथिव्याम् अवयवगुणद्वारा जनिताः भवन्ति। एवञ्च कारणगुणपूर्वकाः कार्यगुणाः दृश्यन्ते पृथिव्यप्तेजो वायुषु। अतः पृथिव्यप्तेजो वायूनाम् एषः शब्दः गुणः न भवितुम् अर्हति। अतः पृथिव्यप्तेजो वायूनां शब्द ये गुणाः कार्यगुणपूर्वकाः, शब्दस्तु कारणगुणपूर्वको न भवति। तस्मात् शब्दः तत्र भवितुं नार्हति। कार्यान्तर अप्रादुर्भावाच्च शब्दः स्पर्शवताम् अगुणः। अन्यदपि लिङ्गम् उक्तम्। शब्दः स्पर्शवतां पृथिव्यप्तेजो वायूनां गुणो न भवति। किमर्थं? कार्यान्तर अप्रादुर्भावाच्च। यतः शब्दः वीणा वेणु मृदंगादिपटहादौ कार्ये शब्दः उपलभ्यते। तस्य कारणगुणपूर्वकत्वम् अनायत्य अङ्गीकार्यम्। यतः यः शब्दः मृदंगादिषु जायते, मृदंगावयवे शब्दो नास्ति चेत् मृदंगे कथं जायते? भेरी अवयवेषु शब्दो नास्ति चेत् भेर्यां कथं जायते? तस्मात् शब्दः तत्र भवितुमर्हति इति कश्चन आक्षेपः। तदर्थम् उत्तरं दत्तं स्पर्शवतां गुणैव भवितुमर्हति। किमर्थं? कार्यान्तर अप्रादुर्भावाच्च। यतः तन्तु कपालादिषु रूपरसादिकं सजातीयं रूपरसाद्यन्तरं जनयति इति अस्माभिः दृष्टम्। एवं वीणावेणुमृदङ्गादिषु उत्पद्यमानः शब्दः एवं सजातीय शब्दान्तरं जनयति इति न लक्षितम्। किमर्थम् इति चेत् अवयवेषु शब्दाभावेपि साक्षात् मृदंगे शब्दोत्पत्तिः भवति इति अभिप्रायः। वस्तुतस्तु साक्षात् मृदंगे शब्दोत्पत्तिर्जायते अवयवेषु शब्दाभावेपि, परन्तु अवयवेषु नीलरूपाद्यभावे पटे नीलरूपम् उत्पद्यते इति नास्ति। अवयवेषु निःशब्देष्वपि साक्षात् अवयवनि शब्दः उत्पद्यते इति दृष्टम्। अतः शब्दस्य जनने कारणगुणः अपेक्षितः इति नास्ति इत्यतः
शब्दः स्पर्शवतां गुणो न भवति इति अत्र समाधानम् उच्यते। कथम् एतद् युज्यते? पूर्वमेव उक्तं खलु अस्माभिः कारणगुणपूर्व अत्र कार्यगुणः कारणगुणपूर्वकः इति प्रकृतं, न तु कार्यान्तरं न खलु न वै खलु कार्यान्तरं कारणगुणात् विजातीयो गुणः कार्ये प्रादुर्भवति। न शुक्लेभ्यस्तन्तुभ्यः उत्पन्नस्य वाससः कृष्णं रूपम् उत्पद्यते, न कृष्णेभ्यः रक्तं न रक्तेभ्यः शुक्लमिति। तदेवं कार्यान्तर अप्रादुर्भावाच्च प्रतिपद्यामहे कारणपूर्वकः कार्यगुणः इति। एवञ्च कार्यान्तर अप्रादुर्भावाच्च इत्यनेन पूर्वनियमः एव स्थिरीकृतो भवति। यत्र यत्र अस्माभिर्लक्षितं सजातीय कार्यान्तरमेव उत्पद्यमानं दृष्टमस्ति, तस्मात् अन्ये गुणाः शब्दमतिरिच्य अन्ये गुणाः रूपादयः कारणगुणपूर्वकाः भवन्ति। शब्दस्तावत् कार्यगुणपूर्वको न भवति। किमर्थं? तत्र सजातीय शब्दान्तरापेक्षा न दृश्यते। अवयविनी शब्दोत्पत्ति काले अवयवेपि स शब्दः अपेक्षितः इति नास्ति इत्यतः साक्षादेव शब्दस्य उत्पद्यमानत्वात् रूपरसादिवत् अयं पृथिव्यादीनां गुणो न भवति इति। पृथिव्यादिषु शब्दः निराकृतः। एवञ्च पृथिव्यादिषु शब्दः यदा निराकृतः, पृथिव्यप्तेजो वायुषु निराकृतश्चेत् अवशिष्टानि द्रव्याणि भवन्ति आत्म मनः काल देशो। दिक्कालयोः विशेषगुण एव नास्ति, अथ अवशिष्टम् आत्मगुणः, आत्मनि विशेषगुणो भवति। परन्तु परत्र समवायात् प्रत्यक्षत्वाच्च नात्मगुणः न मनोगुणः। प्रत्यक्षत्वात् मनोगुणः इति वक्तुं न शक्यते। मनोगुणाः सर्वे अप्रत्यक्षाः। ये मनोगुणाः सन्ति मनसः एव अप्रत्यक्षत्वात् अतीन्द्रियत्वात्, मनः अतीन्द्रियं, मनसः एव अतीन्द्रियत्वात् मनोगुणानामपि अतीन्द्रियत्वम् अङ्गीकरणीयम्। यदि आश्रयः एव अतीन्द्रियः तर्हि तदाश्रिताः गुणाः अपि अतीन्द्रियाः भवन्ति। अतः मनोगुणत्वेन इति शब्दः स्वीक्रियते, सः अतीन्द्रियः स्यात्। अशब्दः न मनोगुणः प्रत्यक्षत्वात्। मनोगुणाः तावत् प्रत्यक्षाः न भवन्ति। यः यः मनोगुणः सः सः न प्रत्यक्षः। आत्म शब्दश्तावत् प्रत्यक्षः, तस्मात् न मनोगुणः इत्युपसंहारः। एवमेव शब्दः नात्मगुणः परत्र समवायात्। यदि आत्मगुणः स्यात् तर्हि आत्मनि समवायः अपेक्षितः। यदि आत्मनि समवेतः गुणः ज्ञानवत् आत्मन्नेव अहं शब्दवान् इति प्रत्यक्षः स्यात् सर्वस्यापि। अहं शब्दी अहं ज्ञानी इतिवत्, अहं जानामि इतिवत् अहं शब्दामि इतिवत् प्रत्यक्षः स्यात्। कस्यापि एवं प्रत्यक्षं नास्ति। ततः परत्र समवायात् अन्यत्र समवेतत्वेन शब्दस्य अनुभवात् आत्मसमवेतत्वेन शब्दस्य अननुभवाच्च न आत्मगुणः। एवञ्च शब्दः नात्मगुणः आत्मसमवेतत्वेन अप्रतीयमानत्वात् इति वक्तुं शक्यते। परत्र समवायाच्च प्रत्यक्षत्वाच्च नात्मगुणः न मनोगुणः। परिशेषात् तर्हि इदानीं सर्वाणि द्रव्याणि वारितानि चेत् अतिरिक्तं द्रव्यम्, अष्टद्रव्यातिरिक्तं द्रव्यं किञ्चित् सिद्ध्यति, तदेव आकाशम्। परिशेषात् लिंगम् आकाशस्य। शब्दः लिंगं, लिंगं नाम अनुमानद्वारा शब्द आकाश साधकम् इत्यर्थः। अनुमानद्वारा आकाश साधकः शब्दः। शब्दः क्वचिदाश्रितः गुणत्वात् रूपवत्। रूपवत् यद्यद् गुणत्व यो गुणः
सः सः क्वचिदाश्रितः यथा रूपं रूपः गुणः रूपे गुणत्वमस्ति तत्र किञ्चिदाश्रित किञ्चित् द्रव्याश्रितत्वमस्ति पृथिव्याश्रितत्वमस्ति तर्हि शब्दस्यापि पृथिव्याद्याश्रितत्वं भवतु इति चेत् तत् निराकृतं बाधकानि सन्ति एवञ्च बाधकानुमानसहकृतात् एतादृश अनुमानात् किं सिद्ध्यति अष्टद्रव्यातिरिक्तद्रव्याश्रितत्वं सिद्ध्यति एवञ्च अष्टद्रव्यातिरिक्तं यत्किञ्चित् द्रव्यं तदेव आकाशम् एवञ्च आकाशस्य धर्मिग्राहकमानेन सामान्यतः सिद्धे धर्मिणि धर्माः साध्यन्ते परन्तु अत्र धर्मी एव साध्यते एवञ्च एतादृश अनुमानानि धर्मिग्राहकाणि अनुमानानि इत्युच्यन्ते धर्मिग्राहक अनुमानेषु धर्मिणः एव सिद्धिः नूतन धर्मसहितं किञ्चित् द्रव्यमेव सिद्ध्यति तद्द्रव्यं कथं सिद्ध्यति इत्युक्ते तद्द्रव्यं बाधक यानि यानि बाधकानि पूर्वं दृष्टानि तादृश बाधक धर्मरहितं किञ्चित् द्रव्यं सिद्ध्यति तेन तादृश बाधकानि अत्र न भवन्ति एवञ्च आकाशमपि अप्रत्यक्षमस्ति इत्यतः अनुमेयः भवति नैयायिकानां मते पृथिव्यप्तेजो वायुपर्यन्तं द्रव्याणि प्रत्यक्षानि आत्मा प्रत्यक्षः स्वात्मा प्रत्यक्षः आकाश काल दिक् परात्मा मनांसि एतानि द्रव्याणि तावत् अप्रत्यक्षानि भवन्ति अनुमेयानि भवन्ति आकाशमनुमेयं कालः अनुमेयः दिक् च अनुमेयः परात्मानश्च अनुमेयाः ईश्वरोऽपि अनुमेयः एवं मनः अपि अनुमेयम् एवं रीत्या अनुमान प्राधान्यमेव भवति वैशेषिकाणां मते पुनः किमर्थं मया उक्तम् इत्युक्ते एतत् किञ्चित् अस्माभिः अन्येपि अंशाः अस्माभिः ग्राह्याः धर्मिग्राहकमानस्य प्राबल्यं धर्मिग्राहकमानस्य सामर्थ्येन कथं धर्मिणः सिद्ध्यन्ति बाधकधर्मरहिताः धर्मिणः कथं सिद्ध्यन्ति इत्यस्माभिः द्रष्टव्यं तद् ईश्वरानुमाने स्पष्टं भविष्यति अतः ईश्वरानुमानस्य सम्यक् ग्रहणाय पूर्वमेव अस्माभिः वारं वारम् एतत् उक्तम् द्रव्यत्वनित्यत्वे वायुना व्याख्याते वायुदृष्टान्तेन वायुना इत्युक्ते वायुदृष्टान्तेन द्रव्यत्वनित्यत्वे यथा वायुप्रकरणे अस्माभिः तत् द्रव्यत्वं नित्यत्वादिकं समर्थितं तथा आकाशस्यापि समर्थनीयम् इत्यर्थः एवञ्च आकाशमपि यतः आकाशस्य अवयवाः न सन्ति सावयवद्रव्यत्वाभावात् आकाशः नित्यमित्येव अङ्गीकर्तव्यं यथा वायुप्रकरणे वायुपरमाणोः निरवयवद्रव्यत्वात् नित्यत्वं स्वीकृतं तथा आकाशप्रकरणेपि आकाशस्य निरवयवद्रव्यत्वात् नित्यत्वं स्वीकरणीयम् इत्युक्तम् अथ बहूनि आकाशानि भवन्तु किं तेन इति चेत् तत्त्वम् एकत्वं कथम् इत्युक्ते भावेन यथा सत्ता एका तया एव सर्वं सत्पदार्थेषु सन्नितिप्रत्ययः निरोढुं शक्यः तर्हि किमर्थम् अनुमितस्य द्रव्यस्य नानात्वे प्रयोजनाभावे किमर्थं नाना आकाशानि स्वीकर्तव्यानि आकाशम् एकम् एकेनैव आकाशेन निर्वाहे किमर्थम् अनुमानप्रसङ्गे अतिरिक्तस्य आकाशस्य स्वीकारः इति तत्त्वं भावेन इति एवञ्च पश्यन्तु प्रत्यक्षेण यदि वस्तूनि सिद्धानि भवन्ति तर्हि प्रत्यक्षतः यदि द्रव्यं नाना इति सिद्धं नाना इत्येव स्वीकर्तव्यम् यथा घटादिषु घटाः नाना सन्ति अनुमानसिद्धेषु विषयेषु यत्र अनुमानं लिङ्गमेव नानात्वाभावे सिद्ध्यमानस्य वस्तुनः नानात्वस्वीकाराभावे नानात्वं यदि न स्वीक्रियेत तर्हि लिङ्गमेव नोपपद्यते इति चेत् लिङ्गस्य अनुपपद्यमानत्वं चेत् लिङ्गम् अनुपपन्नं भवति इति चेदेव
सिद्ध्यमानस्य द्रव्यस्य नानात्वं स्वीकर्तव्यं। यथा परात्मानः नाना इति स्वीक्रियन्ते। अहमस्मि, अन्यशरीरेषु विद्यमानाः आत्मानः नाना इति अस्वीकृत्य एक एव आत्मा सर्वत्र वर्तते इति अङ्गीकारे नानाशरीरेषु कथं नाना व्यवहारः? यदि आत्मा एक एव तर्हि एकस्य आत्मनः सन्निकर्षे कथं नाना व्यवहारः नाना भोगाः सम्भवन्ति? तर्हि एकैकस्मिन् शरीरे एकैकः आत्मा इति स्वीकरणीयम् इति कृत्वा हेतोः अनुपपद्यमानत्वकारणेन अनुमिताः आत्मानः नाना भवन्ति। ईश्वरानुमाने तावत् अनेके ईश्वराः किमर्थं न भवन्ति इत्युक्ते एकस्य ईश्वरस्य इच्छाविरोधेन ईश्वरान्तरस्य कार्यं यदि भवति तर्हि ईश्वरयोः परस्परविरोधे सति किमपि कार्यं न सिद्ध्येत्, परन्तु कार्यञ्च प्रत्यक्षतः सिद्धमस्ति। एकेनैव ईश्वरेण एतत् सर्वं कृतमित्यङ्गीकारे लाघवं विरोधाभावश्च इति कृत्वा एकस्यैव ईश्वरस्य अङ्गीकारः ईश्वरनानात्वे लिङ्गं नास्ति। एवञ्च यावता द्रव्येण स्वीकृतेन लिङ्गम् उपपद्यते तावत् द्रव्यं स्वीकर्तव्यम्। आकाशे स्वीक्रियमाणे लिङ्गम् उपपद्यते, शब्दाश्रयः किञ्चित् द्रव्यम् अपेक्षितं, तद् नाना इति अङ्गीकरणे किमपि कारणं नास्ति। अदर्थम् एकम् आकाशमिति स्वीकृतं। केनचित् पृष्टं शब्दास्तावत् नाना भवन्ति, तर्हि शब्दाश्रयाः नाना भवन्तु इति चेत् शब्दाः नाना भवन्ति चेदपि शब्दाश्रयस्य एकत्वे किमपि बाधकं नास्ति। अतः अनुमानेन यदा साध्यं किञ्चित् साध्यते तत् साधनीयं द्रव्यं नाना भवति वा एकं भवति वा इति विचारे क्रियमाणे नानात्वाभावे यदि लिंगं नोपपद्येत तर्ह्येव नानात्वं स्वीक्रियते। अन्यथा लाघवयुक्तिबलात् तत्र एकमेव द्रव्यं सिद्ध्यति इति शास्त्रकारस्य अभिप्रायः। च कल्पनायामपि लघुनि कल्प्यमाने लाघवेनैव अनुमानस्य सार्थक्यं बलञ्च। तस्मात् यत्र यत्र अनुमानं प्रवर्तते तत्र यावता स्वीकारे लाघवं लिङ्गस्य उपपत्तिश्च तावदेव अस्माभिः स्वीक्रियते इति शास्त्रकाराणाम् अभिप्रायः। तेन तत्त्वं भावेन इति सूत्रेण यथा सत्तायाः एकत्वस्वीकारे अपि सन्निधिप्रत्ययाः सम्भवन्ति, लाघवयुक्तिः यथा तत्र प्रयुक्ता तथा आकाशस्य एकत्वेपि लाघवयुक्तिरेव प्रमाणम् इत्यर्थः। अतएव शब्दलिङ्गाविशेषात् विशेषलिङ्गाभावाच्च इत्युक्तम्। अत्र शब्दलिङ्ग अविशेषात् वैभवे सति सर्वेषां शब्दानां तदेकाश्रयतयैव उपपत्तौ आश्रयान्तरकल्पनायां कल्पना गौरवम् इत्यर्थः। एवं शब्दलिङ्ग अविशेषात् एकमेव लिङ्गं तद् शब्दलिङ्गस्य कोऽपि विशेषः भवितुं नार्हति। नाना स्वीकारे अथवा एकस्य आकाशस्वीकारे वा नाना स्वीकारे वा तत्र भेदः कोऽपि न भवति। नानात्वस्वीकारे विशेषलिङ्गं किमपि नास्ति। तस्मात् एकत्वस्वीकारे अपि लाघवसद्भावात् एकमेव आकाशमिति तत्त्वम्। ननु आकाशस्य एकत्वं तावदस्तु वैभवात् परममहत्त्वं यत् सर्वत्रापि शब्दः उपपद्यते, सर्वत्रापि आकाशमपि उपपद्यते, परमः एकस्य आकाशस्य अणुत्वं तावत् न भवति इत्यतः परममहत्त्वमपि अस्तु। शब्द असमवायिकारणत्वात् संयोगविभागावपि स्याताम् एकपृथक्त्वं कथम्? अतः
तदनुविधानात् एकपृथक्त्वं च एकत्वानुविधानात् एकपृथक्त्वं तत्र एकपृथक्त्वं यत्र यत्र एकत्वं दृष्टं तत्र तत्र एकपृथक्त्वम् एवञ्च एकपृथक्त्वम् इति पृथक् किञ्चित् सिद्ध्यति अग्रे तावत् एकपृथक्त्वविषये आह्निकपरिसमाप्तौ एकपृथक्त्वविषये किञ्चित् अस्ति इति उच्यते मानसप्रत्यक्ष विषय विशेषगुणवद्द्रव्य लक्षणम् आन्निकार्थः तत्र मानसिकप्रत्यक्षभूत विषय विशेषगुणवद्द्रव्यं तत्र एकैकस्य द्रव्यस्य के गुणाः कति गुणाः इत्यादि विचाराः क्रियन्ते तत्र तावत् आकाशस्य गुणाः अपि विचारिताः आकाशे तावत् संख्यापि अस्ति पृथक्त्वमपि अस्ति तत्र तावत् ईषद्विचारः मया क्रियते एकपृथक्त्वस्य द्विपृथक्त्वस्य कुत्र उपयोगः इति विचारः मया कृतः यथा पृथक्त्वं नाम किं प्रथमं सर्वप्रथमं पृथक्त्वम् इति भेदापेक्षया किञ्चित् पृथक्त्वम् अपेक्षितम् अस्ति वा इति विचारः करणीयः भेदस्तावत् यत्र वस्तुनो द्रव्य यत्र वस्तुद्वयं भवति तत्र भेदः भवत्येव यथा घटयोः भेदः घटः घटान्तरात् भिद्यते घटः पटात् भिद्यते जातिभेदात् घटजातिः भिन्ना पटजातिर्भिन्ना गौः व्याघ्रात् भिद्यते मनुष्यः इतरप्राणिभ्यः भिद्यते तत्र भेदः अस्त्येव जातिभेदात् सजातीयेषु वस्तुष्वपि परस्परं भेदः तेषां परिमाणादिभेदात् गुणभेदात् यथा घटः घटान्तरात् भिद्यते परिमाणभेदात् तेषां परिमाणे कथं भेदः सम्पन्नः इत्युक्ते अवयवभेदात् अवयवे कथं भेदः सम्पन्नः इत्युक्ते परमाणुपर्यन्तं गन्तव्यमस्ति दणुकभेदात् तृणुकभेदात् दणुकभेदात् तृणुकादिभेदः सिद्धतात् परमाणुभेदात् दणुकभेदः सिद्धः एवञ्च परमाणुभेदः अस्माभिः स्वीकरणीयः परमाणुषु कथं भेदः सिद्धः इत्युक्ते विशेषः इति उक्तम् अतएव विशेषाः स्वीकृताः प्रतिपरमाणु विशेषाः सन्ति ते विशेषाः इतरेभ्यः परमाणुभ्यः परमाणुं भेदयन्ति विशेषयन्ति इत्युक्तम् नित्यद्रव्यवृत्तयः विशेषाः अनन्ताः एव इति नैयायिकाः वैशेषिकाः अतएव एते वैशेषिकाः प्रतिवस्तु भेदं स्वीकुर्वन्ति इत्यतः विशेषम् अङ्गीकुर्वन्ति इत्यतः भेद प्रतिवस्तु भेदम् अङ्गीकृत्य भेद समर्थनाय विशेषम् अङ्गीकुर्वन्ति इत्यतः एते विशेषाः वैशेषिकाः पृथिव्याप्ते यथा पदार्थेषु द्रव्य गुण कर्म सामान्य विशेषाः स्वीकृताः परमाणुषु तेन भेदः जातः आकाशमपि दिक्कालात्मभ्यः आकाशो भिन्नः यथा दिगपि सर्वत्र वर्तते विभुः कालोपि सर्वत्र वर्तते विभुः आकाशमपि सर्वत्र वर्तते विभुद्रव्यम् आत्मा अपि सर्वत्र वर्तते विभुद्रव्यम् एवञ्च विभुद्रव्येषु परस्परं भेदस्तावदस्ति तत्र विशेषाः सन्ति ततः भेदः आत्मा कथं अन्यात्मनः भिद्यते इत्युक्ते विशेषात् आकाशात् कथं भिद्यते विशेषात् आकाशः कालात् कथं भिद्यते विशेषात् एवञ्च आकाशकालदिक् कालादिषु सर्वत्र विद्यमानेषु पदार्थेषु द्रव्येषु परस्परं भेदः विशेषसिद्धः वस्तुतः पृथक्त्वं नैव दृश्यते भेदः अस्ति यतः अतएव वयं कालम् आकाशं च पृथक् कर्तुं वयं न शक्नुमः पृथक् दर्शयितुमपि न शक्नुमः तर्हि पृथक्त्वं कुतः अङ्गीकरणीयम्
यथा पटे रूपमस्ति, एकः पटः अस्ति, अस्मिन् पटे रूपमस्ति, पटरूपयोः पृथक्त्वं साधयितुं न शक्यते। किमर्थं? पटः रूपं पटात् पृथक् न भवति, पृथक् कृते दर्शयितुमेव न शक्यते। इदं रूपम्, अयं पटः इति वक्तुमेव न शक्यते। एवञ्च कोऽपि गुणः द्रव्यात् पृथक् दर्शयितुमेव न शक्यते। तस्मात् तयोः अपृथक्त्वमस्ति, पृथक् सिद्धिर्नास्ति। परन्तु हस्तयोः द्रव्ययोः पृथक् सिद्धिरस्ति, इदम् अस्मात् पृथक् इति दृश्यते। एवञ्च इदमस्मात् पृथक् इति यत्र प्रतीतिर्जायते तत्रैव पृथक्त्वं स्वीक्रियते। यत्र द्रव्ययोः तावान् असम्भेदो जातः, यथा नीरक्षीरयोः यदा सम्भेदो जातः, मिश्रणं जातं, तदानीं पृथक् कर्तुं न शक्यते। पृथक् कर्तुं शक्यते, परन्तु पृथक् न दृश्यते। एवं तर्हि तत्र वयं पृथक्त्वं नास्ति इति वदामः। यदा च तयोः पृथक्त्वं साधितं भवति तदानीं पृथक् भवति। एवञ्च भेदस्तु अस्ति, नीरक्षीरयोः मिश्रणेपि पृथक्त्वं नास्ति, अपि तु भेदो अस्ति। एवञ्च यत्र द्रव्ययोर्द्वयोः मिश्रणं वा एकस्थानापन्नत्वं वा अथ एकस्य अपराश्रयत्वेन पृथक् सिद्धिर्नास्ति चेत् तर्हि पृथक्त्वं नास्ति इत्युच्यते। अतः आकाशकालादिष्वपि भेदः अङ्गीक्रियतां, पृथक्त्वम् अस्ति वा इति विचारः कश्चित् भवति। अयं प्रश्नः अवगतः इति मन्ये। यत्र द्रव्य हस्तयोर्द्रव्ययोः भेदोऽपि अस्ति, पृथक्त्वमपि अस्ति। नीरक्षीरयोः भेदः अस्ति एव, नीरक्षीरयोः मिश्रणे कृते, परन्तु पृथक्त्वं नास्ति। आकाश रूपस्य पटस्य च मध्ये गुणद्रव्ययोर्मध्ये पृथक्त्वं नास्ति, भेदः अस्ति, पृथक्त्वं नास्ति। एवञ्च पृथक्त्वं भेदः इति धर्मद्वयम् अस्माभिः अङ्गीकर्तव्यम्। यत्र गुणक्रिययोः गुणद्रव्ययोः क्रियाद्रव्ययोः पृथक्त्वं नैव लक्षितम् अस्माभिः। तस्मात् यत्र यत्र तादृशं पृथक्त्वं नास्ति तत्र अपृथक् सिद्धिरस्ति इत्यतः समवायः स्वीकृतः। पृथक् सिद्धिः काल आकाशयोः पृथक् सिद्धिरस्ति वा इति चेत् नास्ति। कालः यत्र अस्ति तत्र देशोऽप्यस्ति, यत्र देशः तत्र कालः। कालदेशयोः पृथक् सिद्धिः यदा नास्ति तर्हि कथं भवद्भिः पृथक्त्वं तत्र स्वीक्रियते? किमर्थं पृथक्त्वम् अपेक्षितं? भेदः तावत् अङ्गीक्रियताम्, पृथक्त्वं किमर्थम् अङ्गीक्रियते इति प्रश्नः भवति। परन्तु पृथक्त्वम् अङ्गीकृतं, पृथक्त्वम् अपेक्षितं भवति। किमर्थमिति चेत् यद्यपि पृथक्त्वं प्रत्यक्षसिद्धं नास्ति, किमर्थमित्युक्ते कालदेशयोः पृथक्त्वं प्रत्यक्षसिद्धं नास्ति। प्रत्यक्षेण कालदेशयोः प्रत्यक्षमेव नास्ति चेत्, कालदेशयोः नाम कालदिशोः कालात्मनोश्च अतीन्द्रियत्वात् प्रत्यक्षमेव नास्ति चेत् तेषां पृथक्त्वं कथं प्रत्यक्षं सिद्धं भवेत्? भेदस्तु अस्ति, भेदस्तु अनुमानेन सिद्धः। यथा द्रव्यद्वयम् अनुमानेन सिद्धं तथा भेदोऽपि सिद्धः। तर्हि भेदः अपि प्रत्यक्षसिद्धो नास्ति। स्वात्मनः अन्येषां च प्रत्यक्षसिद्धः, परन्तु अन्येषां प्रत्यक्षसिद्धः यावत्पर्यन्तं धर्मी प्रत्यक्षसिद्धः नास्ति तत् भेदोऽपि प्रत्यक्षसिद्धः नास्ति। इदानीं पृथक्त्वमपि किमर्थम् अङ्गीकर्तव्यं? भेदेनैव साधिताम् इत्युक्ते न। इदमस्मात् पृथक् इति प्रत्यक्षसिद्ध्यभावेपि तयोः यथा भेदः तथा पृथक्त्वमपि अस्ति। किमर्थम् इति चेत् यदि कालाकाशयोः पृथक्त्वं न स्यात् तर्हि यदा यथा कालस्य विनियोगः तत्र आकाशस्यापि विनियोगः स्यात्।
यत्र यत्र दिशः विनियोगः तत्र कालस्यापि विनियोगः स्यात्। यत्र यत्र आकाशस्य विनियोगः तत्र द्रव्यान्तरस्यापि विनियोगः इति स्यात्, तथा नास्ति। आकाशं परित्यज्य कालस्यैव कालमात्रस्य कारणत्वं स्वीक्रियते, सर्वाश्रयत्वं स्वीक्रियते। एवञ्च सर्वाश्रयत्वात् कालस्य दिशः अपि सर्वाश्रयत्वात् कालस्यापि सर्वाश्रयत्वात् तत्र तेषां सर्वाश्रयत्वम् अन्यापेक्षं नास्ति। तस्मात् कालः सर्वाश्रयः तत्र आकाशं विनापि कालः सर्वाश्रयः। यथा रूपिद्रव्यस्य कारणत्वं चेत् तत्र रूपमपि तेन सह भवत्येव। पृथक्कृत्य अस्माभिः रूपिद्रव्यस्य कारणत्वं वक्तुं न शक्यते, रूपं पृथक्कृत्य। तथा अत्र कालस्यैव सर्वाश्रयत्वम् इत्युक्ते आकाशहितस्य कालस्य सर्वाश्रयत्वम् इति नास्ति अर्थः। आकाशं तत्र कालः सर्वाश्रयत्वे तस्य प्रयोगः एव नास्ति, सम्बन्धः एव नास्ति। एवञ्च तेषां यथा भेदः तथा पृथक्त्वमपि सहजसिद्धमस्ति इति अङ्गीकरणीयम् इति शास्त्रकारस्य अभिप्रायः। तथापि जनानां बहूनां सन्देहः अस्ति, तेषां पृथक् सिद्धिरस्ति वा? पृथक् सिद्धिर्नास्ति चेत् अपृथक्त्वमेव अस्ति, तर्हि पृथक्त्वं किमर्थम् अङ्गीकरणीयम् इति एकं मतं। तेषाम् अपृथक्त्वमस्ति इति एकं मतम्। अपृथक्त्वम् अस्ति इत्येतावता तयोः त्रयोः तर्हि समवायः स्वीक्रियताम् इति चेत् तयोः समवायः नास्ति। यथा परस्परं तत्र परस्परम् आश्रयत्वस्य वा कार्यकारणभावस्य वा अभावात् समवायो नास्ति इति वक्तव्यमिति केषाञ्चन मतं। केषाञ्चन मतं तेष्वपि पृथक्त्वमस्ति। किमर्थमित्युक्ते पृथक्त्वं न केवलं पृथक्त्वं नास्ति चेत् तेषां सहप्रयोगः स्यात्, सहविनियोगः स्यात्। सहविनियोगः नास्ति चेत् पृथक्त्वमेव स्वीकरणीयं भवति इति पृथक्त्वम् अङ्गीकरणीयमेव इति कृत्वा एतेषु द्रव्येषु पृथक्त्वमपि स्वीकृतं कैश्चित्। तत्र मतभेदस्तु अस्ति पृथक्त्वस्वीकारे। एकपृथक्त्वं द्विपृथक्त्वम् इति किम् एतत् इति प्रश्नश्चेत् परमाणुद्वाभ्यां परमाणुभ्यां यदा द्वणुकम् उत्पद्यते, द्वाभ्यां त्रिभिः द्वणुकैः त्रिणुकम् एकम् उत्पद्यते। तत्र तावत् पृथक् पृथक् एतानि द्रव्याणि पूर्वं सिद्ध्यन्ति। पृथक् परमाणुद्वयं यदा च संयुक्तं भवति तदा तयोः परमाणोः द्वयोः आश्रित्य एकं द्वणुकम् उत्पद्यते। अयं सूक्ष्मः अंशः। द्वौ परमाणौ संयुक्तौ भवतः द्वयोः परमाणोः आश्रितं किञ्चित् द्वणुकं जायते। तच्च द्वणुकं द्वाभ्यां परमाणुभ्यां भिन्नं भवति वा इत्युक्ते भिन्नमस्ति। यथा तौ परमाणौ भिन्नौ द्वणुकं भिन्नं, परन्तु पृथक् सिद्धं नास्ति। तत्र पृथक्त्वं नास्ति, तयोः भेदः अस्ति परन्तु पृथक्त्वं नास्ति। अत्र तावत् यत् पृथक्त्वं नास्ति इत्युक्तं तत्र क्वचित् द्वाभ्यां पृथक्त्वं नास्ति इति वक्तव्यं भवति। एकेन पृथक्त्वं नास्ति इति नास्ति, द्वाभ्यां पृथक्त्वं नास्ति, द्विपृथक्त्वं किञ्चित् अपेक्षते। अन्यथा यत्र च एकमेव द्रव्यम् एकमेव रूपं तर्हि तत्र तस्मात् एकपृथक्त्वम् अस्ति एकपृथक्त्वं नास्ति इति वक्तुं शक्यते। परन्तु द्वाभ्यां द्रव्याभ्यां सह यदि सम्बन्धः तर्हि द्विपृथक्त्वं तत्र अङ्गीकरणीयं भवति, द्विपृथक्त्वं नास्ति इति अङ्गीकरणीयं भवति। तस्मात् द्विपृथक्त्वं किञ्चित् अस्ति, द्विपृथक्त्वं नास्ति इति वक्तुं शक्यते इति कृत्वा यथा एकपृथक्त्वं तथा द्विपृथक्त्वमपि अङ्गीकरणीयं, त्रिपृथक्त्वमपि अङ्गीकरणीयम् इत्येवं क्रमेण द्विपृथक्त्वादिकं
अपि किञ्चित् अङ्गीकृतमस्ति इति वैशेषिकाः कथयन्ति। परन्तु एषः बहु सूक्ष्मः विषयः। एतत् सर्वं द्विपृथक्त्वादिकं निराकर्तुं शक्यते इति। पृथक्त्वमेव निराकृतं वस्तुतः सप्त एते रघुनाथशिरोमणिना पदार्थ अस्य ग्रन्थे तेन सर्वे एते पृथक्त्वादयः पदार्थाः भेदापेक्षया भिन्नाः एव न सन्ति इति कृत्वा निराकृताः एव सन्ति। द्विपृथक्त्वादिकमपि निराकृतमस्ति। तस्मात् वैशेषिक पदार्थेषु इतोपि विप्रतिपत्तयः बह्व्यः सन्ति इत्यतः निश्चितरूपेण अस्माभिः वक्तुं न शक्यते यत् अयमेव सिद्धान्तः, एते पदार्थाः, एते गुणाः, एते धर्माः सर्वथा सिद्धाः इति वक्तुं नैव शक्यन्ते। तथापि एवं विचारस्तु प्रवर्तते। एवञ्च एते विचाराः अनुक्ताः आसन् इति कृत्वा मया अद्य एते विचाराः विस्तृतया वर्णिताः। एवं रीत्या वैशेषिकभाष्ये द्वितीयाध्यायस्य आद्यमाह्निकं समाप्तम्। द्वितीयाह्निकं च पुष्पवस्त्रयोः सति सन्निकर्षे गुणान्तराप्रादुर्भावः वस्त्रे गन्धाभावलिङ्गम् इत्यारभ्य एतावत्पर्यन्तं भूतानां लक्षणानि गन्धादीनि परिचिकीर्षुः गन्धादीनां स्वाभाविकत्वम् औपाधिकत्वं च व्यवस्थापयन् आहा गन्धवत्वादिलक्षणम् उक्तं यदस्ति तस्य कथं सङ्गमनम् इत्यादि विषये विचारः इदानीम् आरभ्यते। एकैकस्मिन्नपि विषये लक्षणे परीक्षा अपि क्रियते। अतः द्वितीयाध्यायस्य इतः आरम्भः। तत्र पृथिव्याः गन्धवत्वं लक्षणम् उक्तम्। तत्र पुष्पं तावत् सगन्धम् इत्यस्माकम् अनुभवः। वस्त्रं तावत् निर्गन्धम् इत्यप्यनुभवः। तयोः सन्निकर्षे सति तयोः सन्निकर्षो यदा जायते पुष्पं सगन्धं तेन वस्त्रमपि सगन्धं भवति। गन्धवान् भवति वस्त्रं गन्धवत् इत्यनुभवः भवति। गुणान्तराप्रादुर्भावः वस्त्रे गन्धाभावलिङ्गम्। रूपरसगन्धस्पर्शाः यत्र कारणगुणक्रमेण उत्पद्यन्ते तत्र स्वाभाविकाः भवन्ति, अन्यथा न। अन्यथा अन्यसंयुक्तत्वादेव तत्र भवन्ति। यथा समीरणे उपलभ्यमानं सौरभं, शिलातले उपलभ्यमानं शैत्यं, जले उपलभ्यमानम् औष्ण्यं लक्षणं भवति तत् न भवति। यथा वायौ सौरभ्यमस्ति चेत् तत्तु वायुपनीत पृथिवी परमाणूनां, पृथिवी गणुकादीनाम् अथवा पृथिवी अणूनाञ्च सम्बन्धात्। एवं शिलातले पृथिव्याम् उपलभ्यते चेत् शैत्यं, शिलाखण्डं यदि शीतलं भवति तर्हि तत्र शिलाखण्डस्य तस्वभावो नास्ति, अपि तु जलसम्बन्धात्। जले औष्ण्यं यदा अनुभूयते तत्तु तेजस्सम्बन्धात् इति। तत्तु लक्षणत्वेन न स्वीक्रियते, स्वभावतः सिद्धमेव लक्षणं भवति। तद् यदा उपपादयितुं तत्र पुष्पवस्त्रयोः इति सामान्यदृष्टान्तः दत्तः। न हि कनककेतकी कुसुम सन्निकृष्टे वाससि कनककेतकी कुसुम सौरभम् उपलभ्यमानं वाससः, सामान्यः दृष्टान्तः अयम्। एवञ्च वस्त्रे यदि सौगन्ध्यम् अनुभूयते तर्हि वस्त्रस्यैव सहजः गुणः नास्ति सः। यथा अस्माभिः सेण्ट् इति गन्धः स्थाप्यते वस्त्रे, तर्हि तद् वस्त्रमेव तादृशम् इति केनापि नोच्यते। किमर्थम् इति चेत् अन्वयव्यतिरेकात्। यदा यदा च यस्मिन् काले अस्माभिः सेण्ट् सम्बन्धः स्थापितः तस्मिन्नेव काले गन्धः अनुभूयते,
यजा च तत्र सम्बन्धो नास्ति गन्धः नानुभूतः इति अन्वयव्यतिरेकाभ्याम् अस्माभिः किं दृश्यते एतत् सेण्ट् इत्यस्य गन्धः तैलस्य गन्धः न तु एष गन्धः वस्त्रस्य किं लिङ्गमुक्तं गुणान्तर अप्रादुर्भाव इति गुणान्तरात् कारणगुणात् अप्रादुर्भावः अनुत्पत्तिः एवञ्च यत्र स्वभावः इति गन्धः कस्य वस्तुनः स्वभावः इत्युक्ते अवयवगुणवशात् यदि वस्त्रे कश्चन गुणः समायातः सः गुणः वस्त्रस्य स्वभावः स्वाभाविकगुणः अवयव कारणीभूतात् कारणीभूत अवयवगुणात् यदि नोत्पन्नः तर्हि सः अस्वाभाविकः एवञ्च वस्त्रे तावत् गन्धः केवलं कुसुमसम्बन्धात् न तु अवयवीभूत कारणीभूत अवयव गुणप्रयुक्तः गन्धो नास्ति तस्मात् सः स्वाभाविको गन्धो नास्ति गुणान्तर अप्रादुर्भावः नाम कारणगुण अनुत्पन्नः अयं गन्धः वस्त्रे नास्ति सः गन्धाभावलिङ्गं गन्धः स्वाभाविको नास्ति इत्यर्थः यदि हि वस्त्रे यः गन्धः उपलभ्यते सः तस्य स्वाभाविकः स्यात् तदा तदवयवेषु तन्तुषु अपि केदिकनिकषात् पूर्वं तत्र वस्त्रे च उपलभ्येत न चैवं तथा च विवादाध्यासितः गन्धः न वस्त्रसमवेतः तदवयगुण अजन्य विशेषगुणत्वात् शीतोष्णस्पर्शादिवत् एवञ्च अवयवगुणजन्य गुणत्वे एव अवयवजन्य गुणः भवति चेदेव सः गुणः तत्समवेतः इति वक्तुं शक्यते अन्यथा तत्समवेतो न भवति इति एतत् उदाहरणं दर्शयित्वा एतेन उदाहरणेन यत्र स्वाभाविको धर्मः गुणः कारणगुणपूर्वकः स एव लक्षणं भवति अर्हति अन्यत् सर्वं लक्षणं न भवति इति अग्रे व्यवस्थापयति शास्त्रकारः अतः व्यवस्थितः पृथिव्यां गन्धः यतः स्वाभाविकं गन्धं पृथिव्यां लक्षणमाह पृथिव्यां व्यवस्थितः अयोगान्ययोगाभ्यां परिच्छिन्नः निर्णीतः गन्धः पृथिव्याः लक्षणं भवति इत्यर्थः अत्र यदि प्रश्नाः सन्ति चेत् बहवः प्रश्नाः यद्यपि श्रीमता धवल पटेल महोदयेन पृष्टाः ते केपि मया अस्पृष्टाः सन्ति इदानीम् इतः परं यदा ते प्रश्नाः इतः परं विस्तृतरूपेण यदा स्वीक्रियन्ते पृथिव्यादीनां लक्षणानां निरूपणं यदा भवति तेषां प्रश्नानां यतः ते सर्वे प्रश्नाः भाष्य पदार्थ भाष्योपरि अस्ति पूर्वं सूत्राण्येव अस्माभिः व्याख्यायन्ते सूत्रव्याख्यानात् परं यदा वयं भाष्यपठनाय प्रवृत्तामहे तदानीं तत् पश्यामः इति कृत्वा मया परित्यक्तम् अतः तान् प्रश्नान् विहाय के प्रश्नाः सन्ति चेत् तान् प्रश्नान् पृच्छामि नमस्ते सर हाँ नमस्ते sir, you said that Akash and Dish etc. they differ because of Vishesh. So for Aadhar of Vishesh, we need to have some Parmanu. Vishesha stand only in Parmanu. This is what I understand. So do Akash and Dik also have Parmanu in that sense? No. Vishesha is property of not only Paramanus. It is property of Nitya Dravya Vrittaya. For Nitya Dravyas, including Akasha and Kala, Dik, Atma, Visheshas exist. Okay. So they are over and above Parmanu. They also reside in Nitya Dravya. Yes. Okay. Thank you. Over and above Parmanus. Wherever we find the difference, we need difference where we don't have any other reason. We come to a conclusion there is a Vishesha. Just like Paramanus, then Nitya Dravyas, like Akasha and Akala, etc.
Thank you, sir. नमो नमः।